प्रेयर्स ऑफ ध्रुव महाराज। ध्रुव उवाच योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। एकस्त्वमेव भगवन् इदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषम्। सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसु वद्विभासि। त्वद्दत्तया वयुनयेदमचष्टविश्वं सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः। तस्यापवर्ग्यशरणं तव पादमूलं विस्मर्यते कृतविदा कथमार्तबन्धो। नूनं विमुष्टमतयस्तव मायया ते ये त्वां भवाप्ययविमोक्षणमन्यहेतोः। अर्चन्ति कल्पकतरुं कुणपोपभोग्यम् इच्छन्ति यत्स्पर्शजं निरयेऽपि नॄणाम्। या निर्वृतिस्तनुभृतां तव पादपद्मा ध्यानाद्भवज्जनकथा श्रवणेन वा स्यात्। सा ब्रह्मणि स्वमहिमन्यपि नाथमाभूत् किं त्वन्तकाशिलुलितात् पततां विमानात्। भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहताममलाशयानाम्। येनाञ्जसोल्बणमुरुव्यसनं भवाब्धिं नेष्ये भवद्गुणकथामृतपानमत्तः। तेन स्मरन्त्यतितरां प्रियमीशमर्त्यं ये चान्वदः सुतसुहृद्गृहवित्तदाराः। ये त्वब्जनाभवदीयपदारविन्दा सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः। तिर्यन्नगद्विजसरीसृपदेवदैत्या मर्त्यादिभिः परिचितं सदसद्विशेषम्। रूपं स्थविष्टमजते महदाद्यनेकं नातः परं परमवेद्मि न यत्र वादः। कल्पान्त एतदखिलं जठरेण गृह्णन् शेते पुमान् स्वदृगनन्तसखस्तदङ्के। यन्नाभिसिन्धुरुहकाञ्चनलोकपद्मं गर्भेद्युमन् भगवते प्रणतोऽस्मि तस्मै। त्वं नित्यमुक्तपरिशुद्धविबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवांस्त्र्यधीशः। यद्बुद्ध्यवस्थितमखण्डितया स्वदृष्ट्या दृष्टा स्थितावधिमखो व्यतिरिक्त आस्ये। यस्मिन् विरुद्धगतयो ह्यनिशं पतन्ति विद्यादयो विविधशक्तय आनुपूर्व्यात्। तद्ब्रह्म विश्वभवमेकमनन्तमाद्यम् आनन्दमात्रमविकारमहं प्रपद्ये। सत्याशिषो हि भगवंस्तव पादपद्मम् आशिष्तथानुभजतः पुरुषार्थमूर्तेः। अप्येवमर्य भगवान् प्रतिपाति दीनान् वाश्रेव वत्सकमनुग्रहकातरोऽस्मान्। हरे कृष्ण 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 हरे हरे। हरे राम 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 हरे हरे।